अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपदान् गृहाश्रमी गुरोर्गिराकाननमित्य दृष्टवान् सुदृष्टशीलां कुलाहमदाकुलां स्वधप्रशान्तोऽपि तदा हृदाशय स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमीभवन् पुनर्दधौ भवन्नामयुधेः सुदेरदि समृत्युकाले यमराजकिङ्गरान् भयङ्करां स्त्रीन् अभिलक्षयन् भिया पुरामनात् त्वल् दुराशयस्यापि तदास्य निर्गद त्वदीयनामाक्षरमात्रवैभवाद् पुरोऽपि पेदुर्भवदीय मनोरमा अमुं च सम्भाष्य विकर्षदो पडान् विमुञ्च निवारिदास्तेज भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृदे कृदे विभो दण्डनमस्ति पण्डिता न निष्कृति किं विदिदा भवादृशाम् इति प्रभो त्वल्परुषा बभाषिरे श्रुति विहिता व्रदादय पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्दति द्वयी इति प्रभो त्वल् पुरुषाभभाषिरे अनेन वो जन्मसहस्रकोटिभिः कृतेषु पापेष्वभि इति प्रभो त्वल् नृणामबुद्ध्याभिमुकुन्दकीर्तनम् दहत्य महिमास्य तादृश यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वल् पुरुषा इदीरितैर्याम्यभटैरभासृदे भवल् च गणेतिरोहिदे भवल् स्मृतिं कञ्चन कालमाचरन् भवल्पदं प्रावि भवद्भटैरसौ स्वकिङ्गरावेदनशङ्कितोऽयम त्वदङ्घ्रिभक्तेषु न गम्यतामिधि स्वकीयभृत्या न शिशिक्षदुच्चगैः सदेववादालय नाद पाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्दनारायण किलगुरो भगवन्नमस्ते ॐ श्रीगुरुवायुरप्पा शरणं शरणम्